संस्कृतेन सम्भाषणं कुरु, जीवनस्य परिवर्तनं कुरु। संस्कृतेन सम्भाषणं कुरु। यत्र यत्र गच्छसि पश्य तत्र संस्कृतं, संस्कृते संरक्षणं कुरु, जीवनस्य परिवर्तनं कुरु। जीवनस्य लक्ष्यमस्ति किम्? जीवनस्य लक्ष्यमेव संस्कृतस्य वर्धनं। स्फूर्तिरस्ति तत्र प्रीतिरस्ति, स्फूर्तिरस्ति प्रीतिरस्ति संस्कृतस्य वर्धने। जिजीविषाम संस्कृताय, रक्षयाम संस्कृतिं, समर्पयाम संस्कृताय जीवनम्। संस्कृतेन सम्भाषणं कुरु, जीवनस्य परिवर्तनं कुरु, संस्कृते संरक्षणं कुरु। जागृयाम वयं प्रेरयाम, जागृयाम प्रेरयाम सर्वहिन्दुसोदरान्। सम्पिबाम वयं पाययाम, सम्पिबाम पाययाम संस्कृतामृतं सदा। देशहिता चिन्तनं विना यस्य जीवनं, व्यर्थमेव तस्य गह्य जीवनम्। संस्कृतेन सम्भाषणं कुरु, जीवनस्य परिवर्तनं कुरु, संस्कृते।